नमस्ते प्रिय प्रेक्षकाः। अत्र ज्योतिषविषये योगफल अध्यायः एव वयं चर्चां कुर्मः। कल्याणवर्मणः स्वीयग्रन्थे सारावल्यां सविशदं द्विग्रह तिग्रह चतुर्ग्रह पञ्चग्रह योगाः प्रतिपादयन्ति। अत्र त्रिग्रहयोगे एव सूर्य कुज बुधानां त्रिग्रहयोगः अहमत्र चर्चां नयामि। आदावेव अस्य योगसम्बन्धि पद्यम् अहं पठामि। भवति ख्यातो मल्लसाहसिको निष्ठुरो विगतलज्जः धनसुकळत्ररहितः सह स्थितैः अर्कज सौम्यैः। अत्र अर्कज सौम्यैः, अर्क अज सौम्यैः। सूर्य अजः इत्यस्य कुजः इत्यर्थः। सूर्य कुजः सौम्यैः। सौम्यः इत्यस्य सोमस्य अपत्यं पुमान् सौम्यः चन्द्रपुत्रः। एतैः त्रिग्रहैः सहितः नरः कीदृशः भवति इत्येव अस्य श्लोकस्य पद्येन अस्माकम् अवगन्तुं पठन्तुं शक्यते। स्वयं नरः ख्यातः भवति, सः प्रसिद्धः भवति। ख्यातिः अस्य अस्ति इति ख्यातः, सः विख्यातः भवति। ख्यातिः इत्यस्य प्रशस्तिः इत्यर्थः। सः प्रशस्तयुक्तः भवति, सः मल्लयुद्धनिरतः भवति, सः द्वन्द्वयुद्धनिरतः भवति इत्यर्थः। अत्र मल्लशब्देन कायिकाभ्यासप्रदर्शनात् अथवा तस्य परिशीलकवद् अथवा ईदृश केन्द्राणां स्वामित्वेन च सः धनार्जनं करोति इत्येव मल्लशब्देन अवगन्तुं शक्यते। सः साहसिकः भवति। साहसिक इत्यस्य यत्कार्यं यः असमीक्ष्य करोति सः साहसिकः। सः चिन्तारहितः भूत्वा एव झटित्येव कर्मणि व्यापृतः सन् स्वस्य धनं शान्तिं च नाशयति इत्यर्थः। सः सम्यक् आलोचनां विना प्रवर्तमानः एव वर्तते इत्यर्थः। सः निष्ठुरः भवति, सः क्रूरः भवति, सः क्रूरकर्मणि व्यापृतः भवति। अत्र द्विग्रहयोगे सूर्यकुजयोः योगे च अघरदमित्येव अर्थः। अघेरथः सः पापकर्मणि रतः। अत्र बुधः अस्ति चेत् अत्र पापकर्मणि सः कुटिलश्च भवति। कौटिल्येन एव पापकर्मणि रतः भवति एषः जनः इत्यर्थः। अतः परं सः विगतलज्जः भवति। विगता लज्जा यस्य सः लज्जारहितः भवति, सः निर्लज्जः भवति इत्यर्थः। सः धनसुकळत्ररहितः भवति, सः धनरहितः भवति, सुकळत्ररहितश्च भवति। सः सुपुत्रया भार्यया च हीनः भवति। धनविषयेपि सः धनरहितः भवति इत्यर्थः। सः अकिञ्चनः भवति इति अवगन्तुं शक्यते। धन्यवादः।